तथागतां तां व्यथितामनिन्दितां व्यपेतहर्षां परिदीनमानसां शुभां निमित्तानि शुभानि भेजिरे नरं श्रियादिष्टमिवोपजीविनः तस्यास्युभं वाममराळपक्ष्मराजीवृतं कृष्णविशालसूत्रं प्रास्पन्दतैकं नयनं सुते स्यामीनाहतं पद्ममिवाभिताम्रम् भुजश्च चार्वञ्चिदपीनवृत्तः परार्ध्यकालागरिचन्दनार्हः अनुत्तमेनाध्युषितः प्रियेण चिरेण वामः समवेपताशु गजेन्द्रहस्तप्रतिमश्च पीनः तयोर्द्वयोः संहतयोस्तु जातः प्रस्पन्दमानः पुनरूरुरस्याः रामं पुरस्तात् स्थितमाजिजिक्षे शुभं पुनर्हेमसमानवर्णम् ईषद्रजोद्भस्तमिवामलाक्ष्याः वासस्थितायाः शिखराग्रगत्याः किञ्चित् परिस्रंसतचारुगात्र्याः एतैर्निमित्तैरपरैश्च शुभ्रोः सम्बोधिता प्रागतिसाधुसिद्धैः वातातपक्लान्तमिव प्रणष्टम् वर्षेण बीजम् प्रतिसञ्जहर्ष तस्याः पुनर्बिम्बफलाधरोष्ठम् स्वक्षिभृतेशान्तमरालपक्ष्म वक्त्रम् बभासे सितशुक्लदंष्ट्रम् राहोर्मुखाच्चन्द्र इव प्रमुक्तः सा वीतशोकाव्यपनीततन्द्री शान्तज्वरा हर्षविवृद्धसत्त्वा अशोभतार्यावदनेन शुक्ले शीतांशुनारात्रिर्वोदितेन इत्यार्षे श्रीमद्रामायणे आदिकाव्ये सुन्दरकाण्डे 29 सर्गः आपदामपहर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् जेत्यधिमलो रामो लक्ष्मणश्च महाबलः राजा जेति सुग्रीवो राघवेणाभिपालितः दासोऽहम् कोसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनूमान् चित्रसैन्यानाम् निहन्ता मारुतात्मजः न रावणसहस्रम् मे युद्धे प्रतिबलम् भवेत् शिलाभिस्तु प्रहरतः पादपैश्च सहस्रशः अर्दयित्वा पुरीम् लङ्कामभिवाद्य च मैथिलीम् समृद्धार्ध्यो गमिष्यामि शताम् सर्वरक्षसाम् श्रीरामाय नमः।